श्री महालक्ष्मी कवचम्। अस्य श्री महालक्ष्मी कवचमन्त्रस्य ब्रह्मा ऋषिः, गायत्री छन्दः, महालक्ष्मीर्देवता, महालक्ष्मी प्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच। समस्तकवचानां तु तेजस्वि कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुरुवाच। महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितम्। ब्रह्मोवाच। शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा घ्राणं पातु वरारोहा जिह्वाम् आम्नाय रूपिणी मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी बाहू द्वौ द्रविणी पातु करौ हरिवराङ्गना वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वराही सक्थिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इन्दिरा पातु जङ्घे मे पादौ भक्तनमस्कृता नखान् तेजस्विनी पातु सर्वाङ्गं करुणामयी। ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये।